सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। चतुर्थः श्लोकः। तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनि मृडो भवदेकदेशः नामानि मे कुरु पदानि च हा विरिञ्चैत्यादौ रुरोद किल तेन स रुद्रनामा। पदच्छेदः। तावत् प्रकोपम् उदितं प्रतिरुन्धतः अस्य भ्रूमध्यतः अजनि मृडः भवदेकदेशः नामानि मे कुरु पदानि च हा विरिञ्च इति आदौ रुरोद किल तेन सह रुद्रनामा। अन्वयः। तावत् उदितं प्रकोपं प्रतिरुन्धतः अस्य भ्रूमध्यतः भवदेकदेशः मृडः अजनि हा विरिञ्च मे नामानि पदानि च कुरु इति सः आदौ रुरोद किल तेन सह रुद्रनामा भवति। अथ रुद्रस्य प्रादुर्भावम् आह। ब्रह्मणः आज्ञायाः निरासस्य फलं वर्णयति। तावत् तदा यदा एवं पुत्रैः स्वानुशासनं प्रत्याख्यातं निराकृतं तदा इतः परं यूयं सृष्टिं कुरुत इति ब्रह्मदेवस्य आज्ञा आसीत्। तस्याः आज्ञायाः लङ्घनं यदा सनकादयः कृतवन्तः तदा उदितं प्रकोपम् उत्पन्नं प्रकृष्टं कोपम् अत्यन्तं कोपं वर्धितं कोपं ब्रह्मदेवस्य कोपः उदितं प्रकोपं प्रतिरुन्धतः धिया नियच्छतः अपि कोपं मनसा शमयितुं यत्नं कुर्वतः अस्य ब्रह्मणः उदितस्य कोपस्य नियन्त्रणं कर्तुं प्रयत्नम् अकरोत् कमलभूः। तथाविधस्य तस्य भ्रूमध्यतः भ्रुवोः मध्यतः मध्यात् भवदेकदेशः मृडः अजनि। भवदेकदेशः भवतः एकदेशः एकांशः भवतः विष्णोः एव अंशभूतः अंशावतारः मृडः अजनि भगवान् शङ्करः मृडः अजनि जातवान्। जनि प्रादुर्भावे इत्यस्मात् लुङ्लकारे आत्मनेपदे रूपम्। ईश्वरः शर्व ईशानः शङ्करश्चन्द्रशेखरः भूतेशः खण्डपरशुर्गिरीशो गिरिशो मृडः इति अमरकोशे। मृडः मृड तोषणार्थे मोदनार्थे। ब्रह्मदेवस्य कोपमेव शरीरत्वेन परिगृह्य श्रीशङ्करः तत्र अवतीर्णः। तथा च भागवत सोऽवध्यातः सुतैरेवं प्रत्याख्यातानुशासनैः क्रोधं दुर्विषहं जातं नियन्तुमुपचक्रमे। प्रत्याख्यात अनुशासनैः निराकृत अनुशासनैः सुतैः एवं अवध्यातः अवमानितः सः ब्रह्मा जातं दुर्विषहं दुस्सहं क्रोधं नियन्तुम् उपचक्रमे। धिया निगृह्यमाणोऽपि भ्रुवोर्मध्यात् प्रजापतेः सद्योऽजायत तन्मन्युः कुमारो नीललोहितः। धिया बुद्ध्या निगृह्यमाणः अपि तन्मन्युः कोपः प्रजापतेः ब्रह्मणः भ्रुवोः मध्यात् कुमारः नीललोहितः तथा सद्यः अजायत। भगवतः शिवस्य रुद्रपदवाच्यत्वे हेतुम् अग्रे वर्णयति। भ्रूमध्यात् जातः भगवान् मृडः प्रार्थयति, हा विरिञ्च, हे ब्रह्मन्, हे सृष्टिकर्तः, मे मम नामानि
नामधेयानि अभिधेयानि किञ्च पदानि च स्थानानि च कुरु त्वं विधेहि इति अनेन प्रकारेण सः शङ्करः मृडः आदौ जातः एव आरम्भे एव प्रथममेव रुरोद रोदनं चकार रुदितवान् रुदिर् अश्रुविमोचने इत्यस्मात् लिट्लकारे परस्मैपदे प्रथमपुरुषे एकवचनं रुरोद किल किल इति पुराणादिप्रसिद्धौ तेन तस्मात् कारणात् आदौ एव रोदनात् सः शङ्करः रुद्रनामा रुद्रः नाम यस्य सः रुद्रनामा रुद्राख्यः अभवत् तेन रोदनेन रुद्रः इति नाम प्राप्तवान् भागवते यथा स वै रुरोद देवानां पूर्वजो भगवान् भवः नामानि कुरु मे धातः स्थानानि च जगद्गुरो देवानां पूर्वजः भगवान् सः भवः हे धातः जगद्गुरो मे नामानि स्थानानि च कुरु इति रुरोद तस्य इति एतत् वचः परिपालयन् भगवान् पाद्मः ब्रह्मा भद्रया वाचा अभ्यदात् अवदत् मारुदीः तत् ते करोमि इति हे सुरश्रेष्ठ त्वं सोद्वेगः बालकः इव अरोदीः यत् यस्मात् ततः प्रजाः त्वां रुद्रः इति नाम्ना अभिधास्यति इति भागवते तदुक्तं सोरोदीत् यदरोदीत् तद् रुद्रस्य रुद्रत्वम् इति तैत्तिरीयसंहितायां तदा समुत्पन्नम् अत्यन्तं कोपं शमयितुं यत्नं कुर्वतः तस्य ब्रह्मणः भ्रूमध्यात् भगवतः विष्णोः एव अंशभूतः शङ्करः समजनि सः च जातमात्रे एव हे ब्रह्मन् मम नामानि तथा स्थानानि च विधेहि इति सम्प्रार्थयन् रुरोद अतः सः रुद्रः इति नाम्ना प्रसिद्धः अभवत् इति सारः तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हा विरिञ्चैत्यादौ रुरोद किल तेन स रुद्रनामा ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।